प्रवीणाः यूयं पादस्वस्तिभिः सदा नः यो मा अग्ने भागिनकं चन्तमता भागन्ति कीर्णते अभागमग्ने तं परमामग्ने भागिनं कुरु भाग्यप्रददेवतायै महालक्ष्मी नमः श्रीवत्सः समायुज्यमारोह्यमापीद शोभाभानं महीयते धान्यं धनं पशुं भगवत्कलापं सततं वत्सरं दीर्घमायुः सुमङ्गलीर्यं वधूरिमागं समेतपश्यता सौभाग्यमस्ते दत्तायादास्तं विपरेदना इमां तमिन्द्रमेढस्य पुत्राकं सुभगाङ्कुर दशास्या पुत्रानादेः पतिमेकादशङ्कृति Darsana Homa is the main thing. Then after that we have Ganapati Homa also is obstacle remover. And we have Lakshmi also, Lakshmi Kubera, is for welfare. So we need money. Wherever we need, if we want to run anything, we need money. So that also we need. So that also we are going to do. Main ritual is Sudarsana Homa. आगमार्थं तु देवानां गमनार्थं तरक्कदा गुरुगण्डारं तत्र देवतार्पणलाञ्छनो त्रिवन्ते राजावरणा त्रिवन्देवो बृहस्पतिः त्रिवन्त इन्द्रस्ताग्निस्तराष्ट्रं धारयता समर्पयामि वस्त्र यज्ञ उपवीत आभरणार्थे अक्षतान् समर्पयामि दिव्य परिमल गन्धान् धारयामि गन्धस्योपरि हरिद्रा कुङ्कुमं समर्पयामि पुष्पैः सम्पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः